ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। नमो विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिनिति नामिने। नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम हरे राम राम हरे। हरे कृष्ण। हरे कृष्ण। हरे कृष्ण रंगमंजरी कथमस्ति? सम्यक् अस्मि। उत्तमम्। अस्तु, किञ्चित् संख्या अभ्यासं कुर्मः। अहं वदामि, सर्वे अनुवदन्तु। एकं एकं द्वे द्वे त्रीणि त्रीणि चत्वारि चत्वारि पञ्च पञ्च षट् षट् सप्त सप्त अष्ट अष्ट नव नव दश दश एकादश एकादश द्वादश द्वादश त्रयोदश त्रयोदश चतुर्दश चतुर्दश पञ्चदश पञ्चदश षोडश षोडश सप्तदश सप्तदश अष्टादश अष्टादश नवदश नवदश विंशतिः विंशतिः एकविंशतिः एकविंशतिः द्वाविंशतिः द्वाविंशतिः त्रयोविंशतिः त्रयोविंशतिः चतुर्विंशतिः चतुर्विंशतिः पञ्चविंशतिः पञ्चविंशतिः षड्विंशतिः षड्विंशतिः सप्तविंशतिः सप्तविंशतिः अष्टाविंशतिः अष्टाविंशतिः नवविंशतिः नवविंशतिः त्रिंशत् त्रिंशत् एकत्रिंशत् एकत्रिंशत् द्वात्रिंशत् द्वात्रिंशत् त्रयस्त्रिंशत् त्रयस्त्रिंशत् चतुस्त्रिंशत् चतुस्त्रिंशत् पञ्चत्रिंशत् पञ्चत्रिंशत् षट्त्रिंशत् षट्त्रिंशत् सप्तत्रिंशत् सप्तत्रिंशत् अष्टात्रिंशत् अष्टात्रिंशत् नवत्रिंशत् नवत्रिंशत् चत्वारिंशत् चत्वारिंशत् एकचत्वारिंशत् एकचत्वारिंशत् द्विचत्वारिंशत् द्विचत्वारिंशत् त्रिचत्वारिंशत् त्रिचत्वारिंशत् चतुश्चत्वारिंशत् चतुश्चत्वारिंशत् पञ्चचत्वारिंशत् पञ्चचत्वारिंशत् षट्चत्वारिंशत् षट्चत्वारिंशत् सप्तचत्वारिंशत्
सप्तचत्वारिंशत् अष्टचत्वारिंशत् अष्टचत्वारिंशत् नवचत्वारिंशत् नवचत्वारिंशत् पञ्चाशत् पञ्चाशत् एकपञ्चाशत् एकपञ्चाशत् द्विपञ्चाशत् द्विपञ्चाशत् त्रिपञ्चाशत् त्रिपञ्चाशत् चतुष्पञ्चाशत् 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 पञ्चपञ्चाशत् पञ्चाशत् षट्पञ्चाशत् षट्पञ्चाशत् सप्तपञ्चाशत् सप्तपञ्चाशत् अष्टपञ्चाशत् अष्टपञ्चाशत् नवपञ्चाशत् नवपञ्चाशत् षष्टिः षष्टिः एकषष्टिः एकषष्टिः द्विषष्टिः द्विषष्टिः त्रिषष्टिः त्रिषष्टिः चतुष्षष्टिः चतुष्षष्टिः पञ्चषष्टिः पञ्चषष्टिः षट्षष्टिः षट्षष्टिः सप्तषष्टिः सप्तषष्टिः अष्टषष्टिः अष्टषष्टिः नवषष्टिः नवषष्टिः सप्ततिः सप्ततिः एकसप्ततिः एकसप्ततिः द्विसप्ततिः द्विसप्ततिः त्रिसप्ततिः त्रिसप्ततिः चतुस्सप्ततिः चतुस्सप्ततिः पञ्चसप्ततिः पञ्चसप्ततिः षट्सप्ततिः षट्सप्ततिः सप्तसप्ततिः सप्तसप्ततिः अष्टसप्ततिः अष्टसप्ततिः नवसप्ततिः नवसप्ततिः अशीतिः अशीतिः एकाशीतिः एकाशीतिः द्वयशीतिः द्वयशीतिः त्रयशीतिः त्रयशीतिः चतुरशीतिः चतुरशीतिः पञ्चाशीतिः पञ्चाशीतिः षडशीतिः षडशीतिः सप्ताशीतिः सप्ताशीतिः अष्टाशीतिः अष्टाशीतिः नवाशीतिः नवाशीतिः नवतिः नवतिः एकनवतिः एकनवतिः द्विनवतिः द्विनवतिः त्रिनवतिः चतुर्नवतिः चतुर्नवतिः पञ्चनवतिः पञ्चनवतिः षण्णवतिः षण्णवतिः सप्तनवतिः सप्तनवतिः अष्टनवतिः अष्टनवतिः नवनवतिः नवनवतिः शतम् शतम् संख्याभ्यासः तत्र पञ्चत्रिंशत् त्रिंशत् सार्ध भवति विंशतिः विंशत्यधिक विंशत्यधिक पञ्चविंशतिः पञ्चविंशत्यधिक पञ्चत्रिंशत् पञ्चत्रिंशदधिक चत्वारिंशत् चत्वारिंशदधिक अधिक सम्यक् समयं वदामः एकवादनं
एकवादनम् द्विवादनं द्विवादनम् त्रिवादनं त्रिवादनम् चतुर्वादनं चतुर्वादनम् पंचवादनम षष्ठवादनम वादनं षठवादनम अष्टवादनम् एकनिमिषं पञ्चवादनं पंचवादनम षड्वादनं षड्वादनम षड्वादनम् सप्तवादनम अष्टवादनम नववादनम दश नववादनम् दशवादनम दशवादनम् एकादशवादनम द्वादशवादनम एकादशवादनम त्रिदशवादनम द्वादशवादनम सम्यक् एकवादनं एकवादनम् एकवादनम पञ्चाधिक एकवादनम एकवादनम् दशाधिक अधिक एकवादनम सपाद एकवादनम् एकवादनम विंशत्यधिक विंशत्यधिक एकवादनम पंचविंशत्यधिक एकवादनम पाद एकवादनम पाद एकवादनम पंचत्रिंशत्थिकवादनम पंचविंशति सार्ध अर्ध एकवादनम आर्ध एकवादनम् पंचत्रिंशत् अधिक एकवादनम् अधिक एकवादनम चत्वारिंशत् चत्वार अधिक एकवादनम् एकवादनम चत्वार द्विवादनम् द्विवादनम् उत्तमं सम्यक् उत्तमं पञ्चाधिक दशाधिक सपाद विंशत्यधिक पञ्चविंशत्यधिक सार्ध पञ्चत्रिंशदधिक चत्वारिंशदधिक पादोन दशोन पञ्चोन वादनम् सम्यक् बालकः षड्वादने उत्तिष्ठति बालकः कदा उत्तिष्ठति बालकः सप्तवादने विद्यालयं गच्छति बालकः कदा विद्यालयं गच्छति सप्तवादने विद्यालयं गच्छति बालकः एकवादने गृहम् आगच्छति बालकः कदा गृहम् आगच्छति एकवादने गृहम् आगच्छति बालकः चतुर्वादने पठति बालकः कदा पठति चतुर्वादने पठति बालकः पञ्चवादने क्रीडति बालकः कदा क्रीडति पञ्चवादने क्रीडति सम्यक् प्रश्नः कदा जनकः नववादने कार्यालयं गच्छति जनकः जनकः उत्तरं नववादने कार्यालयं गच्छति जनकः सप्तवादने गृहम् आगच्छति जनकः सप्तवादने गृहम् आगच्छति जनकः अष्टवादने दूरदर्शनं पश्यति जनकः पश्यति जननी षड्वादने मन्दिरं गच्छति बालकः षड्वादने क्रीडति बालकः क्रीडति उत्तमं कदा प्रातःकाले सायंकाले रात्रिकाले मध्याह्नकाले सोमवासरे मंगलवासरे अद्य श्वः परश्वः
प्रपरश्वः ह्यः परह्यः प्रपरह्यः जनवरी मासे फेब्रुवरी मासे चैत्र मासे वैशाख मासे कदा प्रश्नः उत्तरम् अरविन्द महोदय जयकुमार महोदय परस्परं प्रश्नः उत्तरम् अहं 6 उत्तिष्ठामि भवान् कदा उत्तिष्ठति अहं 9 कार्यालयं गच्छामि भवान् कदा कार्यालयं गच्छति एवं कदा उपयुज्य अहं 7 उत्तिष्ठति भवान् कदा उत्तिष्ठति अहं 5 उत्तिष्ठति अहं 7 कार्यालय गच्छति भवान् कदा कार्यालय गच्छति अहं 9 कार्यालयं गच्छामि गच्छामि सम्यक् उत्तमं दानिका भगिनी श्रीरञ्जिनी भगिनी भवती भवती कदा उत्तिष्ठति भवती कदा गच्छति भवती कदा पचति अहं 7 मन्दिरं गच्छति भवती कदा मन्दिरं गच्छति अहं षड्वादनं मन्दिरं गच्छति 6 षड्वादने मन्दिरं गच्छति गच्छामि अहं 8 वादने गृहं आगच्छामि भवती कदा गृहं आगच्छति अहं 5:30 गृहं गच्छामि उत्तमं सम्यक् ईशा भगिनी अनङ्गमञ्जरी अहं 4:04 उत्तिष्ठति त्वां भवती त्वामपि शुद्धमस्ति परन्तु वयं भवान् भवति इति वदामः चिन्ता नास्ति भवान् इस् रेस्पेक्ट्फुल् एवं नास्ति अनन्तरं वदामि किमस्ति भवान् भवती महिला अस्ति भवती कब उत्तिष्ठति कदा उत्तिष्ठति अहं ईशा भगिनी अस्ति ईशा भगिनी अहं प्रातःकाले 5:00 उत्तिष्ठामि अहं प्रातःकाले 8:00 जपं करोमि भवान् कदा जपं करोति अहं 4:04 जपं करोमि सम्यक् उत्तमम् ईश्वरी भगिनी अनङ्गमञ्जरी अहं 5:00 उत्तिष्ठामि भवती कदा उत्तिष्ठति अहं 7:00 उत्तिष्ठामि अहं 7:00 मन्दिरं गच्छामि भवती कदा मन्दिरं गच्छति अहं 6:00 मन्दिरं गच्छामि पूनम भगिनी श्रेयस महोदय अहं 7:00 कार्यालयं गच्छामि भवत्याः कार्यालयं कदा गच्छामि भवती कदा कार्यालयं गच्छति भवती कदा कार्यालयं गच्छति कदां न कदा कदा कार्यालय गच्छति
अहं कार्यालय न गच्छामि। चिन्ता नास्ति, वाक्यं वदतु। पठामि। चिन्ता नास्ति, वाक्यं वदतु। अहम् 8 वादने कार्यालयं गच्छामि। पृच्छतु, अहम् 8 वादने पचामि, भवान् कदा पचति? पृच्छतु। सेम क्वेश्चन पूछना था माताजी। अहम् 8 वादने गृहं भोजनं पचति। भवान् कदा भोजनं पचति? अहं भोजनं न पचामि। अहं केवलं भोजनं करोमि। अहं 8:30 भोजनं पच्यति। सम्यक्। सोनाली भगिनी, वैशाली भगिनी। अहं 5 वादने उत्तिष्ठति। भवत्यः कदा उत्तिष्ठति? भवती कदा? प्रातःकाले चिन्तयति वा? टाइम आई डोंट नो। 7 वादने। ओके, 7 वादने उठामि। भवती मन्दिरं कदा कदा गच्छति? अहं प्रातःकाले 8 वादनं मन्दिरं गच्छामि। सम्यक्, उत्तमम्। अनीश महोदय, ऋषभ वाणीदास महोदय। अहं प्रतिदिने सन्ध्याकाले पुस्तकं पठामि। भवती कदा पुस्तकं ऋषभ पठति? वाणीदास महोदयः अस्ति। ओके, ऋषभ। ओके, भवान् कदा पुस्तकं पठति? नास्ति। वेङ्कट महोदयः अस्ति वा? अस्तु, अरविन्द महोदय वदतु। वेङ्कट महोदय अस्ति। अनीश महोदय पुनः प्रश्नं पृच्छतु। ऋषभ महोदय, वेङ्कट महोदय। वेङ्कट महोदय। अहं प्रातःकाले वेङ्कट महोदय, अहं प्रातःकाले अहं प्रतिदिने सन्ध्याकाले पुस्तकं पठामि। भवान् कदा पुस्तकं पठति? अहं प्रातःकाले सप्तामी भागवतं पठामि। तमाम। वेङ्कट महोदय, प्रश्नः। अहं प्रतिदिनं प्रातःकाले पञ्चामी पूजा पठामि, पूजा करामि। 5 वादने पूजां करोमि। 5 वादने पूजा करामि। भवान् कदा पूजा पठामि? पूजां करोति। पूजां करोति। अहं प्रातःकाले 6 वादने प्रार्थना करोमि। सम्यक्, उत्तमम्। कदा? कदा उपयुज्य प्रश्नः। बालकः कदा विद्यालयं गच्छति? जनकः कदा कार्यालयं गच्छति? रक्षाबन्धनं कदा अस्ति? गुरुपूर्णिमा कदा अस्ति? दीपावली कदा अस्ति? युगादि उत्सवः कदा अस्ति? गुडिपाड्वा कदा अस्ति? एवं कदा, किं, कुत्र, कति, कदा। सम्यक्, अग्रे गच्छामः। लेखनी अस्ति, हस्तः अस्ति। लेखनी हस्ते अस्ति। लेखनी पतति। लेखनी हस्ततः पतति। लेखनी हस्ततः
पतति। चमसः अस्ति, चषकः अस्ति। चमसः चषके अस्ति। चमसः कुत्र अस्ति? चमसः चषके अस्ति। चमसः पतति। चमसः चषकतः पतति। चमसः चषकतः पतति। चमसः अस्ति, चषकः कंसः अस्ति। चमसः कंसे अस्ति। चमसः कुत्र अस्ति? कंसे अस्ति। चमसः पतति। चमसः कंसतः पतति। उत्तमम्। चमसः कंसतः पतति। लेखनी अस्ति, स्यूतः अस्ति। लेखनी स्यूते अस्ति। लेखनी कुत्र अस्ति? लेखनी अस्ति। अहं लेखनीं स्वीकरोमि। अहं स्यूततः लेखनीं स्वीकरोमि। अहं स्यूततः लेखनीं स्वीकरोमि। धनम् अस्ति, धनस्यूतः अस्ति। धनं धनं कुत्र अस्ति? अस्ति। अहं धनं स्वीकरोमि। अहं स्वीकरोमि। अहं धनस्यूततः धनं स्वीकरोमि। हस्तः हस्ततः। चषकः चषकः। कंसः चमसः स्यूतः धनस्यूतः दर्पणः कूर्चः दण्डः सम्यक्। बालकः जनकः सहोदरः पितामहः अध्यापकः विद्यालयः कार्यालयः पुस्तकालयः पुस्तकालयः पुस्तकालयतः विद्यालयः विद्यालयतः। सम्यक्। चित्रमस्ति, पुस्तकम् अस्ति। चित्रं पुस्तके अस्ति। अहं चित्रं स्वीकरोमि। अहं पुस्तकतः पुस्तकं पुस्तकतः। सोपानम् अस्ति। सोपानम् अस्ति। बालकः पतति। बालकः सोपानतः पतति। बालकः सोपानतः। कार्यानम् अस्ति। अहं कुञ्चिकां स्वीकरोमि। अहं कार्यानतः कुञ्चिकां स्वीकरोमि।
कार्यानं कार्यानतः जननी जननी गृहे अस्ति मंदिरं गच्छति जननी गृहतः मंदिरं गच्छति जननी गृहतः मंदिरं गच्छति जननी मंदिरे अस्ति जननी मंदिरे अस्ति क्रीडाङ्गणं गच्छति जननी मंदिरतः क्रीडाङ्गणे गच्छति क्रीडाङ्गणं गच्छति मंदिरं मंदिरतः गृहं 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 गृहतः क्रीडाङ्गणं क्रीडाङ्गणे क्रीडाङ्गणतः नगरं नगरतः वनं वनतः मुम्बै नगरं मुम्बै नगरतः चेन्नै नगरं चेन्नई नगरतः यानं कार्यानं विमानं लोकयानं लोकयानतः पुस्तकं पुस्तकतः सम्यक् बालकः बालकतः पुस्तकं पुस्तकतः स्थालिका अस्ति दीपः अस्ति दीपः स्थालिकायाम् अस्ति दीपः कुत्र अस्ति अहं दीपं स्वीकरोमि अहं स्थालिकातः स्वीकरोमि दीपं स्वीकरोमि सम्यक् पेटिका अस्ति उपनेत्रम् अस्ति अहम् उपनेत्रं स्वीकरोमि अहं उत्तमम् कपाटिका अस्ति वस्त्रमस्ति वस्त्रं कपाटिकायाम् अस्ति अहं वस्त्रं स्वीकरोमि अहं स्वीकरोमि अहं कपाटिकातः वस्त्रं स्वीकरोमि पुस्तकमस्ति उत्पीठिका अस्ति पुस्तकम् उत्पीठिकायाम् अस्ति अहं पुस्तकं स्वीकरोमि अहं उत्तमम् उत्पीठिका उत्पीठिकातः कपाटिका कपाटिकातः वाटिका वाटिकातः पेटिका थालिका थालिकातः मापिका बालिका गायिका महिला अध्यापिका उत्तमं बालकः बालकतः पुस्तकं पुस्तकतः बालिका बालिकातः कूपी अस्ति जलं पतति जलं
कूपीतः जलं कूपितः पतति जलं कूपीतः पतति पतति द्रोणी अस्ति जलं पतति जलं द्रोणीतः द्रोणीतः पतति दर्वी अस्ति पायसम् अस्ति पायसं पतति पायसं पायसं दर्वीतः पतति लेखनी अस्ति मशी पतति मशी लेखनीतः पतति नदी अस्ति जननी नद्याम् अस्ति जननी आगच्छति जननी नदीतः आगच्छति जनकः देहल्याम् अस्ति देहली अस्ति देहली नगरे अस्ति जनकः देहल्याम् अस्ति गृहम् आगच्छति जनकः देहलीतः आगच्छति देहलीतः देहलीतः नदीतः कूपी दर्वी द्रोणी घटी कर्तरी दूरवाणी लेखनी जननी पुत्री सहोदरी पितामही मातामही उत्तमं बालकः बालकतः पुस्तकं पुस्तकतः बालिका बालिकातः जननी जननीतः जननी उत्तमं सम्यक् एकैकः वदति वा अरविन्द महोदय बालकः बालकतः आसन्दः आसन्दतः पुस्तकं पुस्तकतः वाटिका वाटिकातः नदीतः जयकुमार महोदय गायकः गायकतः स्यूतः स्यूततः वनतः वाटिका वाटिकातः अयोध्यातः देहलीतः सम्यक् देहलीतः सम्यक् उत्तमम् अनन्त महोदय हस्तः हस्ततः स्यूतः स्यूततः स्थालिकातः फलतः नगरतः काशीतः उत्तमम् ईश्वरी भगिनी कंसः कंसतः चित्रतः कथातः मापिकातः दूरवाणीतः सम्यक् पूनम भगिनी कंसः कंसतः पुस्तकं पुस्तकतः छुरिकातः द्रोणीतः ईशा भगिनी कूपी कूपीतः
चमसः चमसः चमसतः औषधम् औषधम् औषधतः स्यूतः स्यूतः स्यूततः पेटिका पेटिका पेटिकातः श्रीरञ्जनी भगिनी कर्तरी कर्तरी कर्तरीतः तालः तालः तालतः विमानं विमानं विमानतः पाञ्चालिका पाञ्चालिका पाञ्चालिकातः सोनाली भगिनी चमसः चमसः चमसतः द्रोणी द्रोणी द्रोणीतः कङ्कतं कङ्कतं कङ्कटतं तः फलं फलं फलतः उत्तमं पेटिका हा? पेटिका पेटिका पेटिकातः सम्यक् दानिका भगिनी हस्तः हस्तः हस्ततः दर्वी दर्वी दर्वितः फलं फलं फलतः स्थालिका स्थालिका स्थालिकातः सम्यक् श्रेयस महोदय बालकः बालकः बालकतः बालिका बालिका बालिकातः मित्रं मित्रं मित्रतः जननी जननी जनन्यतः जननीतः जननीतः नदी नदी नदीतः नदीतः वैशाली पुत्र पुत्रतः बालकः बालकतः देशपांडे महोदय विद्यालयः Hare Krishna, am I audible? Yes, you are audible. Yes, you are audible. Yes. लेखनी लेखनीतः पुस्तकं पुस्तकतः स्यूतः स्यूततः फलं फलतः उत्तमं सम्यक् ऋषभवाणीदास महोदय वदतु पदं स्वीकरोतु वदतु हिमालयः हिमालयः हिमालयतः कपाटिका कपाटिकातः फलं फलतः मन्दिरं मन्दिरतः सम्यक् सर्वे उक्तवन्तः वा अस्तु अनङ्गमञ्जरी आसन्दः आसन्दतः उत्पीठिका किं वदति उत्पीठिका उत्पीठिकातः पदद्वयम् उत्पीठिका उत्पीठिकातः उत्पीठिका उत्पीठिकातः कूपी कूपीतः उत्तमं सहोदरः वा सहोदरः कुत्र अस्ति सहोदरः वा सहोदरी सहोदर्याः नाम किम् सहोदरी संस्कृत न वदति एवं वा भवती न पाठयति वा संस्कृत वदामि सहोदरी वदति तत् किम् अस्ति एवं वा भवती पाठयतु संस्कृतं सम्यक् उत्तमम् बालकः बालकतः अस्तु जनकः अस्ति जनकः गृहे अस्ति वाटिकां गच्छति जनकः गृहतः वाटिकां गच्छति सम्यक् जनकः वाटिकायाम् अस्ति देवालयं गच्छति जनकः देवालयं गच्छति वदतु
देवालय हाँ, देवालयं देवालयतः एकनिमिषम् जनकः देवालये अस्ति शालां गच्छति जनकः जनकः देवालयतः शालां गच्छति। गच्छति। शालां गच्छति शालां जनकः शालायाम् अस्ति वित्तकोशं गच्छति जनकः जनकः वित्तकोशं गच्छति। जनकः शालातः वित्तकोशं जनकः शालातः वित्तकोशं गच्छति। उत्तमं जनकः वित्तकोशे अस्ति कार्यालयं गच्छति जनकः कार्यालयं गच्छति। जनकः कार्यालये अस्ति आपणं गच्छति गच्छति। जनकः आपणे अस्ति उपाहारगृहं गच्छति गृहं गच्छति। जनकः उपाहारगृहे अस्ति गृहम् आगच्छति जनकः उपाहारगृहम् आगच्छति। सम्यक् इदानीम् एवं वदामः जनकः गृहे अस्ति उपाहारगृहं गच्छति जनकः उपाहारगृहम् आपणः जनकः आपणः कार्यालयः जनकः कार्यालयः वित्तकोशः वित्तकोशः शाला शालां गच्छति शाला देवालयः जनकः देवालयं गच्छति देवालयः वाटिका वाटिका गृहम् आगच्छति। उत्तमम् जनकः अनङ्गमञ्जरी किं वदति एकः प्रश्नः अस्ति वदतु वित्तकोशः एक्सिस् बैंक वित्तकोशः इति एक्सिस् बैंक ICICI बैंक वित्तकोशः शाला क्या होता है शाला पाठशाला विद्यालयः पाठशाला शाला विद्यालयः माता जी आपणः क्या होता है आपणः बिग बाजार आपणः नल्ली आपणः बिग बाजार आपणस्य नाम बिग बाजार आपणः नल्ली आपणस्य नाम नल्ली वित्तकोशः एक्सिस् बैंक वित्तकोशस्य नाम एक्सिस् बैंक न विस्मरामः सर्वं स्मरामः अस्तु जनकः गच्छति गृहं कार्यालयः जनकः कार्यालयं गच्छति जनकः गच्छति गृहं मन्दिरम् गृहम् आपणः गृहं वाटिका वाटिकां गच्छति वाटिकां गच्छति
वाटिकां गच्छति, वाटिकायाम् अस्ति, तत्र भेदः अस्ति। गच्छति सर्वदा वाटिकां गच्छति, शालां गच्छति, कार्यालयं गच्छति, विद्यालयं गच्छति, नदीं गच्छति। जनकः कार्यालये अस्ति, गृहम् आगच्छति। कार्यालयः गृहं, जनकः गृहम् आगच्छति। आपणः गृहम्, मन्दिरं गृहम्, सम्यक्। लेखनी हस्ततः पतति, लेखनी कुतः पतति? लेखनी हस्ततः पतति। चमसः चषकतः पतति, चमसः कुतः पतति? चमसः पतति। जनकः मन्दिरतः आगच्छति, जनकः कुतः आगच्छति? फलं वृक्षतः पतति, फलं कुतः पतति? गंगा नदी हिमालयतः प्रवहति, गंगा नदी कुतः प्रवहति? गंगा नदी हिमालयतः प्रवहति। कुतः? प्रश्नः कुतः? जनकः आपणतः आगच्छति, गृहम् आगच्छति। जनकः कुतः आगच्छति? जनकः आपणतः आगच्छति। लेखनी हस्ततः पतति, लेखनी हस्ततः पतति। सम्यक्। जलं कूपीतः पतति, कतः पतति? जलं कूपीतः पतति। कुतः? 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 जननी कपाटिकातः वस्त्रं स्वीकरोति, जननी कुतः वस्त्रं स्वीकरोति? वाटिकातः वस्त्रं स्वीकरोति। बालिका वाटिकातः पुष्पम् आनयति, आनयति। जनकः वित्तकोशतः धनम् आनयति, धनम् आनयति। जननी नदीतः जलम् आनयति, जलम् आनयति। गंगा नदी हिमालयतः प्रवहति, गंगा नदी हिमालयतः प्रवहति। पुस्तकम् उत्पीठिकातः पतति, पुत्रः जनकतः धनं स्वीकरोति,
पुत्रः जन- जननीतः धनं स्वीकरोति। पुत्रतः धनं स्वीकरोति जननीतः स्वीकरोति जननीतः धनं स्वीकरोति। पुत्रः पितामहतः धनं स्वीकरोति। पुत्रः धनं स्वीकरोति पुत्रः पितामहतः धनं स्वीकरोति पितामहतः धनं स्वीकरोति। उत्तमम्। कुतः? फलं कुतः पतति? जलं कुतः पतति? जननी कुतः आगच्छति? जनकः कुतः आगच्छति? एवं कुतः वाक्यं वदति वा? एकमेकं प्रश्नः उत्तरं। जयकुमार वदतु। कुतः? बालकः विद्यालयः गच्छति। बालक कुतः गच्छति? बालक विद्यालय गच्छति। न, बालकः गच्छामि। विद्यालयं गच्छति। बालकः कुत्र गच्छति? बालकः बालकः विद्यालयं विद्यालयं गच्छति। बालकः गृहतः विद्यालयं गच्छति। बालकः कुतः विद्यालयं गच्छति? बालकः गृहतः विद्यालयं गच्छति। तत्र भेदः अस्ति। कुत्र गच्छति? विद्यालयं गच्छति। कुतः गच्छति? गृहतः गच्छति। बालक गृहतः विद्यालयं गच्छति। बालक कुत्र विद्यालय गच्छति? बालक गृहतः विद्यालय गच्छति। उत्तमम्। इदानीं चिन्तयन्तु, पूनम भगिनी मम गृहम् आगच्छति। अहं पृच्छामि, भवती कुतः आगच्छति? पूनम भगिनी वदति, अहम् आपणतः आगच्छामि। अहम् एवं मुम्बै नगरतः, देहली नगरतः आगच्छामि। गृहं प्रति अतिथिः आगच्छति तदा किं वदामः? भवान् कुतः आगच्छति? भवती कुतः आगच्छति? सम्यक्। अरविन्द महोदय, कुतः? अहं वाटिकातः गृहम् आगच्छामि। प्रश्नः? भवान् कुतः गृहम् गच्छति? अहं वित्तकोशतः। परस्परं मास्तु, एकैकः वदति। अहं वाटिकातः गृहम् आगच्छामि। सम्यक्। श्रीरञ्जिनी भगिनी, बालकः कुतः पाठशालां गच्छति। बालकः गृहतः पाठशालां गच्छति। सम्यक्। दानिका भगिनी, जनकः वेदकोशातः अपानं गच्छति। जनकः कुतः आपनं गच्छति? उत्तमम्। पूनम भगिनी, जनकः वित्तकोशतः आपणं गच्छति। सम्यक्। पूनम भगिनी, जननी मन्दिरं गच्छति। जननी कुतः मन्दिरं गच्छति? जननी गृहतः मन्दिरं गच्छति। उत्तमम्। ईशा भगिनी, जनकः कार्यानतः कार्यालयं गच्छति। न, कार्यानतः कार्यालयं गच्छति इति न, गृहतः आपणतः। जनकः मुम्बै नगरतः ग्रामं गच्छति। जनकः कुतः ग्रामं गच्छति? सम्यक्। सोनाली भगिनी, जननी नदीतः जलम् आनयति। सम्यक्। आनयति। जननी कुतः जलम् आनयति? श्रेयस महोदय, सम्यक्। जननी धनं वित्तकोश
तः आनयति। आनयति सम्यक्। जननी धनं कुतः कुतः आनयति? कुतः आनयति। सम्यक्। सम्यक्। वैशाली भगिनी। अहं मन्दिरतः विद्यालयं गच्छामि। बालकः गृहतः विद्यालयं गच्छति। प्रश्नः? भवान् कुतः गच्छामि? सोरि, गच्छति। भवान् कुतः विद्यालयं गच्छति? बालकः कुतः विद्यालयं गच्छति? सम्यक्। ऋषभवाणीदास महोदय। अनीश पांडे महोदय। जननी गृहम् आगच्छति। जननी मन्दिरतः गृहम् आगच्छति। भवान् कुतः मन्दिरं गच्छति? उत्तरं भवान् कुतः मन्दिरं गच्छति? भवान् कुतः मन्दिरं गच्छति? अहं विद्यालयतः मन्दिरं गच्छामि। उत्तमम्। ईशा भगिनी। The text actually is going on. अनंत महोदय। अहं वाटिकातः वित्तकोश आगच्छति। वित्तकोश गच्छति। अहं कुतः वित्तकोश गच्छति? सम्यक्। कुतः? ईश्वरी भगिनी। कुतः? पुत्रः जनकतः धनं स्वीकरोति। पुत्रः कुतः धनं स्वीकरोति? सम्यक्। पुत्रः सम्यक्। अनङ्गमञ्जरी वदति वा? कुतः? माताजी कुतः उपयुज्य प्रश्नवाक्यम् उत्तरम्? शीघ्रं शीघ्रं, विलम्बः भवति। जननी कः मन्दिरं गच्छति? जननी गृहतः मन्दिरं गच्छति। उत्तमं। कुतः? स्पष्टं? लेखनी हस्ततः पतति। चमसः चषकतः पतति। अन्य कोऽपि वक्तुम् इच्छति वा? वेङ्कटमहोदय अस्ति वा? सर्वे उक्तवन्तः। श्वः परस्परं भाषणं कुर्मः। कुतः उपयुज्य। भवान् कुतः आगच्छति? भवान् कुतः फलम् आनयति? भवान् शाटिका अस्ति, सम्यक् अस्ति। भवती कुतः शाटिकां क्रीणाति? एवं सर्वं श्वः परस्परं भाषणं कुर्मः। अस्तु, अद्य शान्तिमन्त्रम् उक्त्वा समापयामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। आनो भद्राः क्रतवो यन्तु विश्वतः। विश्वतः। तः बालकः बालकतः।